गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुः कावेरी जले तेषां ते वरुण कलश गणेशायेभ्यां नमः। जल रख ले बगल में, जल बगल में रखो। कहो ओम ओम इदम चंदन, चंदन लगइए कलश में। कहिए ओम चंदनम इदमनुलेपनं समर्पयामि श्री शांति वरुण कलश गणेशायेभ्यां नमः। पांच जगह चंदन लगाए दहो। कहो ओम चंदनम इदमनुलेपनं समर्पयामि श्री शांति वरुण कलश गणेशायेभ्यां नमः। ओम इदम पुष्पम समर्पयामि, फूल चढ़ा दिए। कहिए ओम पुष्पम समर्पयामि श्री शांति वरुण कलश गणेशायेभ्यां नमः। कहिए ओम नमो भूमि पूजन। परमात्मने परम पुरुषोत्तमः श्वेतवाराह जम्बूद्वीपी भारतखंडी आर्यावर्ती मासानंग। एगो सिक्का ले ले, एगो सिक्का ले ले। ठंडा में बैठो। आगू में लेली से। तो ओम नमोद्य परमात्मनि परम पुरुषोत्तमः श्वेतवाराह जम्बूद्वीपे भारतखंडे आर्यावर्ते मासानंग मासोत्तमे जेठ मासे कृष्ण पक्षे पंचम्यां तिथो रविवारस्य अपन नाम ले लो यजमान यजमानी काश्यप गोत्रस्य निमित्तकं सकल परिवार मनोकामना सिद्धार्थं भूमि पूजन निमित्तकं कलश पूजतोषीभ्यां नमः। कलश में गिराए दहो। तो ओम अम्बे अम्बालिके अम कपल्ला छुलो। ओम अम्बे अम्बालिके अम्बालिकाएं श्री शांति वरुण कलश गणेशायेभ्यां नमः। नारियल चढ़ाए दो। को ओम अफला अपुष्पा समर्पयामि श्री शांति वरुण कलश गणेशायेभ्यां नमः। ढकनी रखिए। शांति वरुण कलश गणेशायेभ्यां नमः। ऊपर एक दो। तो ओम दुभ्य चढ़ाए दो। ओम कांडात कांडात ध्रुवंती ध्रुवादानि समर्पयामि श्री शांति वरुण कलश गणेशायेभ्यां नमः। हल्दी चूर्ण चढ़ो। ओम हल्दियं समर्पयामि श्री शांति वरुण कलश गणेशायेभ्यां नमः। ओम हल्दियं समर्पयामि श्री शांति वरुण कलश गणेशायेभ्यां नमः। नैवेद्य चढ़ाए दो। ओम नाना नैवेद्यं समर्पयामि नैवेद्य बतासा। ओम नाना नैवेद्यं समर्पयामि श्री शांति वरुण कलश गणेशायेभ्यां नमः। एगो नैवेद्य चढ़ाए दो पर। ओम नाना नैवेद्यं समर्पयामि श्री शांति वरुण कलश गणेशायेभ्यां नमः। फिर दिया छुई ले। तो ओम अग्निर्ज्योति ज्योति स्वाहा वर्जो ज्योति अरे गिरते ज्योति मट्टी। स्वाहा सूर्यो ज्योति ज्योति स्वाहा। ओम श्री शांति वरुण कलश गणेशाये प्रसन्नो भावः। ओम अग्निर्ज्योति ज्योति स्वाहा वर्जो ज्योति ज्योति स्वाहा सूर्यो ज्योति ज्योति स्वाहा। ओम श्री शांति वरुण कलश गणेशाये भ्याम नमः। धूपत्ती छुई ले। ओम धूपम दीपम समर्पयामि श्री शांति वरुण कलश गणेशाये भ्याम नमः। ओम यज्ञो पवित्रम बलमस्तु तेजः। ओम भूर्भुवस्वः श्री शांति वरुण कलश गणेशाये भ्याम नमः।